जगह नहीं था इसमें, इसलिए पूर्वतन षट्के प्रत्यगात्मनः स्वरूपं भणितम्। इदानी अस्मिन् षट्के परमात्मस्वरूपं परमात्मा अवाप्तौ साधनभूतम् उपासनस्वरूपञ्च भण्यते निगद्यते। यच्च परमात्मस्वरूपम् उपासनस्वरूपञ्च उपसंहारग्रन्थेऽपि वक्ष्यमाणं वर्तते, नाम अष्टादशे अध्यायेऽपि। अत्र उपासनं यद्वर्तते तत् कीदृशं चेत् तदपि उपपादयति। उपासनं तु भक्तिरूपापन्नमेव परमप्राप्त्युपायभूतम् इति वेदान्तवाक्यसिद्धं। तदेव इति अवगम्यते। भक्तिः किम्, उपासनं किमिति चेत् उपासनं भक्तिरेव। केवलं भक्तिः इति चेत् तैलधारावदविच्छिन्नस्मृतिसन्ततिः, तत् ज्ञानमेव। यतोहि स्मृतिः ज्ञानमेव। भक्तिरूपापन्नेन अनेन ज्ञानेन परमपुरुषं प्राप्नोति। अतः ज्ञानान्मुक्तिः इत्यत्र अस्मत्कृते विरोधो नास्ति। केवलात् ज्ञानात् न भवति, अपि तु सन्ततस्मृतिरूप अनुध्यानरूपात् ज्ञानात् मुक्तिः भवति। तदेव स्पष्टयति, सन्ततस्मृतिरूपं ज्ञानमेव भक्तिः, सा भक्तिः एव उपासनं, तदेव परमपुरुषप्राप्तौ उपायभूतं। परमप्राप्त्युपायभूतं तत्, तत् कथं ज्ञायते इति चेत् वेदान्तवाक्यसिद्धं। वेदान्तः उपनिषत् उपनिषद्वाक्यैः इदमेव सिद्धं भवति यत् भक्तिरूपापन्नमेव ज्ञानम् उपासनम् इति। कथं वेदान्तवाक्यात् ज्ञायते, वाक्यात् ज्ञायते, तदप्युपपादयति। तमेवं विदित्वाति मृत्युमेति, तं विदित्वा एव मृत्युम् अत्येति, अतिमृत्युमेति, मृत्युम् अत्येति। संसारसागररूपात् एतस्मात् मृत्योः परस्तात् भवात् अत्येति। केन? तेन वेदनेन। कस्य वेदनेन? तस्य परमपुरुषस्य वेदनेन। अतः विदित्वा इत्युक्तम्, विधिज्ञाने, ज्ञानेन। ज्ञानं तु केवलम् एकं वस्तु पश्यामः चेत् तेन घटज्ञानं भवति, पटज्ञानं भवति, पुस्तकज्ञानं भवति, तथा ब्रह्मज्ञानं वा इति चेत् न। तज्ज्ञानं सन्ततस्मृतिरूपम् अनुध्यानरूपं ज्ञानं, तत् कथं ज्ञायते इति चेत् अग्रे अन्यत्रापि यत् वेदान्तवाक्यं वर्तते तत्सर्वं पश्यामः चेत् ज्ञायते। तदपि दर्शयति पुरुषसूक्ते, तमेव विद्वान् अमृत इह भवति, तं विद्वान् इह अमृतो भवति, तं परमपुरुषं विद्वान् विदित्वा ज्ञात्वा उपास्य इत्यर्थः। इहैव अमृतो भवति, अत्रैव मुक्तः भवति, नाम मरणानन्तरं मुक्तिः निश्चिता इत्यर्थः। अतः तेषां वाक्यानां ज्ञानेन वेदनं विदित्वा ज्ञात्वा इति स्पष्टं।
तद्वेदनं कीदृशमिति चेत् उपासनरूपं वेदनं कथं ज्ञायते आत्मा वा अरे द्रष्टव्य श्रोतव्यो मन्तव्यो निधिध्यासितव्यः अरे इति सम्बोधनं भोः इत्युच्यते खलु तथा अरे आत्मा द्रष्टव्यः आत्मा सः परमात्मा अन्तर्यामी परमपुरुषः परव्यूहविभव अन्तर्याम्यश्चारूपेण विराजमानः द्रष्टव्यः साक्षात्कार्यः तस्य साक्षात्कारः भवति चेदेव मोक्षः तदर्थं किं कर्तव्यं तदर्थं त्रयं कर्तव्यं श्रोतव्यो मन्तव्यो निदिध्यासितव्यः श्रवणं मननं निदिध्यासनम् अपेक्षितम् श्रवणं मननं निदिध्यासनमित्यस्ति खलु निदिध्यासितव्यः निदिध्यासः एव ध्यानं तदेव उपासनम् अतः एकत्र निदिध्यासितव्यः इत्युच्यते अन्यत्र विदित्वा इत्युच्यते अन्यत्र विद्वान् इति वदति अतः सर्वं निदिध्यासनमेव सर्वं ध्यानमेव कस्यापि एकस्य स्पीकर् आन् वर्तते सः म्यूट् कुर्यात् तो म्यूट् करीनाको बाहर् का आवाज् सुनाय दे रहा है है किशन का ही किशन बंद करो स्पीकर बंद करो किशन आई नहीं रहा तत्रा श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इत्यत्र यत् निदिध्यासनमुक्तं तदेव ध्यानं ध्यानमेव सर्वत्रापि विदित्वा विद्वान् इत्यादिना प्रोक्तम् अतः विदित्वा विद्वान् इत्यत्र उच्यमानं वेदनमेव ध्यानम् इति ज्ञायते किञ्च अन्यदपि वाक्यम् आत्मानमेव लोकमुपासीता स्पष्टं वाक्यं सरलः अर्थः आत्मानमेव लोकमुपासीत योऽयं लोकः परिदृश्यमानः वर्तते जनाः जनः लोकस्तु भुवने जने योऽयं जनः उपासकः वर्तते सः आत्मानमेव उपासीत आत्मानं तं परमात्मानमेव उपासीत उपासीत इति शब्दः स्पष्टरूपेण अस्ति उपासनं कुर्वीत एकत्र उपासीत इत्युक्तम् अपरत्र निदिध्यासितव्यः इत्युक्तम् तदेव एकत्र विदित्वा अन्यत्र विद्वान् इत्युक्तम् अतः वेदनं निदिध्यासनमेव विद्वान् इत्यत्र उक्तं वेदनमपि निदिध्यासनमेव उपासनमेव इति स्पष्टं ज्ञायते किञ्च सत्त्वशुद्धौ ध्रुवा स्मृतिः स्मृतिलम्भे सर्वग्रन्थीनां विप्रमोक्षः तत्र सत्त्वगुणः वर्तते चेत् तदानीं स्मृतिः योग्यरूपेण भवति आहारं शुद्धं सेवनीयम् इति किमर्थमुच्यते पूतिपर्युषितादिकं न भोक्तव्यं यद्यत् आपणादिषु उपलभ्यते तत्सर्वं न स्वीकर्तव्यं यत्र क्वापि येन केनापि दीयमानं न भोक्तव्यं किमर्थमुच्यते एवं रूपेण भोजनेन सत्त्वगुणवृद्धिः न भवति यतोहि आहारशुद्धौ सत्त्वशुद्धिः आहारे शुद्धिरस्ति चेदेव सत्त्वगुणवृद्धिः अपि भवति योग्यरूपेण पाकादिकं योग्यसामग्र्यादिकम् उपयुज्य उक्तक्रमेणैव पाकः कार्यः पाकेन पक्तञ्च अन्नादिकं भगवते निवेदनीयं भगवता साक्षात्कृतं भगवता परिपूर्णरूपेण प्रसादीकृतञ्च यद्वर्तते तत् अन्येभ्यः अपि प्रदाय तेन स्वेन भोक्तव्यं तादृशेन इदं शरीरं वर्धनीयं तदानीं सत्त्वगुणवृद्धिः भवति अन्यथा
तमोगुणवृद्धिरेव भवेत्, कदाचित् रजोगुणवृद्धिर्वा भवेत्। अतः रजोगुणेन तमोगुणेन च स्मृतिः योग्या न भवति। इसलिए लोग भाई बोलते हैं ना व्यवहार में, क्या खाया होगा इनको, ऐसा बुद्धि है ऐसा, यथा अन्नम तथैव खलु बुद्धि। केवी अन्न जेवी मन अथ देवी बुद्धि ये उके चित्तम तादृशमेव भवति अन्नानुगुणम्। अतः अन्नम प्रसादीभूतम भगवता अनुगृहीतम अस्मत्कृते योग्यरूपेण प्राप्तम एवञ्च विभिन्न सामग्र्यादिभिः निर्मितं सामग्रीशुद्धिः अपि भवेत्। न केवलं तावदेव, या सामग्रिः उपयुक्ता सा सामग्रिः अपि योग्येन युक्तेन स्वपरिश्रमेण क्रीतञ्च भवेत्। अन्यस्मात् कस्माच्चित् चोरयित्वा तत्र अन्नादिकं प्राप्तं तदपि न भवेत्। अतः शुद्धिः तावत्पर्यन्तमपि अस्ति। अतः तादृशं शुद्धम् अन्नं यदा च वयं भुञ्जामहे तदानां तदानीं सत्त्वगुणवृद्धिः भवति। सत्त्वगुणवृद्धिः वर्तते चेदेव स्मृतिः योग्या भवति। भगवन्तं वयं ध्यातुं यदा जपादिकं कर्तुम् उपविशामः तदानीम् अनुस्यूतबुद्धिः निरन्तरध्यानं तदानीमेव भवति यदा च सत्त्वगुणवृद्धिः वर्तते। अन्यथा बुद्धिरपि विक्षिप्ता भवति, गृहे अन्यत्र किं किं चलति, अन्यः कोऽपि लोके किं करोति इत्येवं रूपेण इव मनः अपि चञ्चलं भवति। चाञ्चल्यं कथमपि निगृहीतव्यं चेत् तदर्थम् अन्नशुद्ध्यादिद्वारा सत्त्वगुणवृद्धिः अवाप्तव्या। जपतपादिकं कर्तव्यम्, अनुष्ठानादिकं विधातव्यं। तादृशं शुद्धं मनः वर्तते चेत् तन्मनसा स्मृतिसन्ततिः भवति। तादृशस्मृतिसन्ततिः वर्तते चेत् अस्मत्कृते ग्रन्थिविमोकः भवति। नाम या ग्रन्थिः लोकेन सह संसारेण सह पशुपुत्रदारादिना सह वर्तते तादृशी ग्रन्थिः लुप्ता भवति। अतः वदति स्मृतिलम्भे सर्वग्रन्थीनां विप्रमोक्षः सत्त्वशुद्धौ ध्रुवा स्मृतिः। अतः स्मृत्या एव ग्रन्थिविमोकः मोक्षः, संसारबन्धात् विमोकः। स्मृतिः वर्तते, स्मृति एव ध्यानं, स्मृतिरेव उपासनं, स्मृतिरेव निधिध्यासनम्। अतः स्मृति तमेव विदित्वा इति चेत् तमेव स्मृत्वा सन्ततं स्मृत्वा तमेव उपास्य मृत्युमत्येति इत्यर्थः स्मृतिलम्भे। एवञ्च भिद्यते हृदयग्रन्थिः, छिद्यन्ते सर्वसंशयाः, क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे। अग्रे अत्रैव छान्दोग्योपनिषदि अपि एवञ्च मुण्डकोपनिषदि अपि इदं वाक्यमायाति यत् भिद्यते हृदयग्रन्थिः, हृदयस्य ग्रन्थिः भिन्ना भवति नाम च्युता भवति। यावत्पर्यन्तं ग्रन्थिर्वर्तते तावत्पर्यन्तं सङ्कुचितं मनः, सङ्कुचिता बुद्धिः, सङ्कुचितं शरीरं, सङ्कुचितं चिन्तनं, सङ्कुचितं केवलम् अहं पदीयः इत्येवं रूपेणैव बुद्धिर्भवति। हृदयग्रन्थिः पूर्णरूपेण लुप्ता चेत्, भिन्ना चेत् तदानीं मोक्षः। तदर्थं किमपेक्षितं? स्मृतिः अपेक्षिता। का स्मृतिः अपेक्षिता? सन्ततस्मृतिः, ध्रुवा स्मृतिः अपेक्षिता, निश्चला स्मृतिः अपेक्षिता। तादृशनिश्चला स्मृतिः एव उपासनं, तादृशनिश्चला स्मृतिः एव ध्यानं, तादृशी निश्चला स्मृतिः एव तादृशी निश्चला स्मृतिः एव अत्र भक्तिः इत्युच्यते। तद् स्मृतिसन्ततिः एव भक्तिः, तदपि तैलधारावत्, घाट् पूर्णरूपेण नन भारपूर्वकं भगवति लीनं भवेत्। तादृशी तादृशी भक्तिः भक्त्या हृदयग्रन्थिविमोकः भवति।
इत्यादिभिः ऐकार्थ्यात् नाम इत्यादि वाक्यैः समान अर्थस्य उपदम्भात् इत्यर्थः एकत्र उपासनमिति वदति एकत्र स्मृतित्वा इति वदति अन्यत्र स्मृत्वा इति वदति अन्यत्र हृदयग्रन्थिभित्वा इति वदति सर्वमपि पूर्णरूपेण उपासनेनैव तादृशं स्थानं मोक्षं नाम विमुक्तिं संसारबन्धात् विमोकञ्च प्राप्नोति इत्यर्थः अतः स्मृतिसन्तानरूपं दर्शनसमानाकारं ध्यानोपासनाशब्दवाच्यम् इति अवगम्यते अतः विदित्वा वेदनम् इति चेत् किमिति चेत् स्मृतिसन्ततिः कीदृशी स्मृतिसन्ततिः इति चेत् दर्शनसमानाकारा स्मृतिसन्ततिः यदा वयं पुरतः हस्ते आमलकं संस्थाप्य पश्यामः चेत् कियती स्पष्टप्रतीतिः भवति तादृशी स्पष्टप्रतीतिः सन्ततस्मृत्यापि भवति अनुस्यूतरूपेण परमात्मनः अनुसन्धानेनापि भवेत् तादृशदर्शनसमानाकारा स्मृतिसन्ततिः एव भक्तिः तादृशदर्शनसमानाकारा स्मृतिसन्ततिः एव ध्यानं तादृशध्यानेन निधिध्यासनेन तं परमपुरुषं प्राप्नोति इत्यर्थः पुनश्च तावता एव पूर्णं न भवति मुण्डकोपनिषत् स्पष्टं पुनः वक्ति उपनिषत् नायमात्मा प्रवचनेन लभ्यः न मेधया न बहुना स्मृतेन यमेवैषतेन लभ्यः तस्यैष आत्मा विवृणुते तनूं स्वाम् अयमात्मा अयं परमात्मा अण्डकोटिब्रह्माण्डनायकः पूर्णपुरुषोत्तमः परमात्मा योऽयं परव्यूह विभव अन्तर्याम्यर्चावताररूपेण वर्तते सः प्रवचनेन न प्राप्यः अहं वारं वारं सायं प्रातः कथाप्रचारप्रस्तावादिकमेव करोमि प्रवचनादिकमेव करोमि विभिन्नानाञ्च भाष्यग्रन्थानाम् उपनिषदाम् एवञ्च गीताप्रभृतीनाञ्च वाचनमेव करोमि प्रवचनमेव करोमि अतः मत्कृते तु सः प्राप्यः एव इत्येवं रूपेण न चिन्तनीयम् अयमात्मा प्रवचनेन न लभ्यः यतोहि प्रवचनं कर्तव्यं चेत् ज्ञानमेव अपेक्षितं ज्ञानमस्ति चेत् एव खलु सः प्रवचनं कर्तुं प्रभवति अतः यः प्रवचनं करोति सः ब्रह्म जानाति इत्यर्थः अतः ब्रह्म जानाति इति चेत् तस्य चिन्तनं करोति इत्यर्थः मेधाविलासः वर्तते इत्यर्थः पूर्णरूपेण उपनिषद्वाक्यम् एवं वदति गीतावचनम् एवमस्ति एवञ्च अस्माकं सनातनपरम्परायाम् आगतानां साधूनाञ्च एतेषाम् आचार्याणां वचनम् एवमस्ति इति सर्वत्रापि समन्वयं कृत्वा विश्लेषणादिकं विधाय मेधाविलासेन यः स्पष्टरूपेण इदमित्थन्तेन रूपेण उपदिशति सः किं जानाति इति चेत् न जानाति तेनापि ज्ञातुं न शक्यते इत्यर्थः अतः वदति न प्रवचनेन न मेधया न बहुना श्रुतेन अहर्निशम् अहं वेदान्तप्रवचनादिकं शृणोमि अहर्निशम् अहं श्रीमद्भागवतकथादिकं पश्य शृणोमि अतः मत्कृते मोक्षः भवेत् परमपुरुषः मत्कृते मार्गं ददाति इत्येवं रूपेण न चिन्तनीयं न बहुना श्रुतेन एकवारं न श्रीमद्भागवतं मया असकृत् बहुवारं श्रुतम् इति वदति चेदपि तेनापि सः परमात्मा न प्राप्यः परन्तु मया अनुस्यूतरूपेण भक्तिः कार्या भक्तिः मया क्रियते परन्तु यदा परमपुरुषः एव स्वयं परमप्रीतः सन् स्वामेव स्वयं प्रकाशयति तदेव तदानीमेव अहं प्राप्यः अतः वदति यमेवैष वृणुते यम् एषः परमात्मा वृणुते वरणं करोति वरराजारूपेण सः परमात्मा यस्य उपासकस्य वर्णनं करोति यथा कन्यावर्णनं करोति वरराजा तद्वत् परमात्मा एतस्य
जीवस्य उपासकस्य वर्णनं करोति वृत्वा आगत्य स्वयं स्वां दर्शयति यमेवै शृणुते तेन लभ्यः तस्यैषा तादृशस्य कृते एव एषः स्वां तनुं स्वां तनुं विवृणुते स्वकीयं तनुं शरीरं दिव्यं विग्रहरूपेण विद्यमानं स्वकीयं रूपं सः परमात्मा वृणुते प्रकाशयति प्रयच्छति तस्मै स्वकीयदर्शनसुखं प्रददाति इत्यर्थः अतः मया उपासनं कृतं मया प्रवचनादिकं श्रुतं स्वतः एव वेदान्तप्रवचनादिकं कृतं बहुश्रुतं मत्कृते तु मोक्षः निश्चितः एव अहं तु परमात्मानं प्राप्नोम्येव इत्येवं रूपेण अहम्भावेन न भाव्यम् अपि तु स्वीयं कर्तव्यमेव स्वेन विधेयं यदा च वयं स्वीयं कर्तव्यम् अनुष्ठानादिकं परमपुरुषस्य दर्शनार्थं कथाप्रस्तावादीनां श्रवणम् एवञ्च अध्ययनादिकं प्रवचनादिकञ्च कुर्मः तदानीं सः परमात्मा एव स्वतः अस्मत्कृते स्वां तनुं दर्शयति इत्यर्थः अथ वदति एवं रूपेण मुण्डकोपनिषदि अपि स्पष्टरूपेण उपपादितत्वात् परेण आत्मना वरणीयता हेतुभूतं स्मर्यमाणविषयस्य अत्यर्थप्रियत्वेन स्वयम् अत्यर्थप्रियरूपं स्मृतिसन्तानमेव उपासनशब्दवाच्यमिति निश्चीयते अनेन एतत् स्पष्टं भवति उपासनम् अत्यर्थप्रियत्वेन क्रियमाणं भवेत् केवलं घटपटादिज्ञानवत् परब्रह्मज्ञानं न यथा शिशोः ज्ञानं तथा मातुः शिशुविषयकं ज्ञानं तथा अस्माकं भवितव्यम् यत् परमात्मा माता वारं वारं शिशुं स्वयं स्मृत्वा समागत्य तस्मै शिशवे पोषणादिकं करोति दुग्धपानादिकं कारयति स्वां स्वयं दर्शयति आगत्य एवं रूपेण परमपुरुषः अपि एनं स्वयम् आगत्य दर्शयति कदा प्रीत्या प्रीतिरस्ति चेत् प्रीतिः कदा उद्भवति यदा च अहं तदीयं भक्तिम् उपासनं सततं स्मरणं करोमि तदा अतः वदति वरणीयता हेतुभूतं वरणं कर्तव्यं चेत् कदा भवति प्रीतिरस्ति चेत् वरणं भवति कन्यायां प्रीतिरस्ति अतः वरराजा कन्यां वृणुते अन्यथा तु न वृणुते एवं जीवे प्रीतिः भवति चेदेव परमात्मा जीवस्य वरणं करोति तर्हि मया किं कर्तव्यं मया अपि अत्यर्था प्रीतिः परमपुरुषे दर्शनीया उत्कटा प्रीतिः परमपुरुषे दर्शनीया तत् कदा भवति कथं भवति उपासनेन भवति सतत अनुस्मरणेन भवति सततं परमपुरुषं ध्यायन् अर्चनादिकं कुर्वन् तमेव सततं स्मरामि चेत् सः परमात्मा मद्विषये अत्यर्थप्रियः भवति परमप्रियः भवति यथा कन्यायाः विषये वरराजा प्रियो भवति तथा जीवस्य उपासकस्य विषये सः परमात्मा परमप्रियः भवति अत्यर्थप्रियो भूत्वा स्वयमेव आगत्य एतस्मै स्वीयं दर्शनसुखं प्रयच्छति अतः तत्र साधनं किम् इति चेत् केवलं वेदनं न अपि तु सततस्मरणरूपं वेदनं नाम स्मृतिसन्ततिः अत्यर्थप्रियत्वेन स्मृतिसन्ततिः पूर्णरूपेण परमप्रेम्णा परमपुरुषस्य अनुध्यानं तदे सा एव भक्तिः परमप्रीत्या परमपुरुषस्य सततमनुसन्धानमेव भक्तिः
तादृशभक्त्या एव परमपुरुषः प्रीतः भवति. प्रीतो भूत्वा स्वां दर्शयितुं साक्षात्कारं स्वकीयं दातुं स्वयमेव आयाति. अतः अत्यर्थप्रीतियुक्ता स्मृतिसन्ततिः एव भक्तिः, सा भक्तिः एव उपासनं, तादृशेनैव उपासनेन परमपुरुषः प्राप्यः. नाम परमपुरुषः स्वां दर्शयति, तदेव भक्तिः इत्युच्यते. तत्कथं ज्ञायते? स्पष्टं लिङ्गपुराणोक्तं वचनमपि उद्धरति. स्नेहपूर्वमनुध्यानं भक्तिरित्युच्यते बुधैः. बुधैः ज्ञानिभिः भक्तिः का उच्यते इति चेत् अनुध्यानं भक्तिः. अनुसृत्य ध्यानम्, अनुसृत्य स्मृतिः. एकां स्मृतिम् अनुसृत्य अपरा स्मृतिः, अपरां स्मृतिम् अनुसृत्य अन्या स्मृतिः. एवं रूपेण अनुध्यानं, तत्र किमपेक्षितं? प्रेमविशेषः अपेक्षितः, प्रीतिः अपेक्षिता. अत्यर्थप्रीतिः एव प्रेम भवति. प्रेमपूर्वमनुध्यानमेव भक्तिः. तादृश्या भक्त्या एव अयं परमात्मा प्राप्यः. प्रेमपूर्वमनुध्यानमेव भक्तिः इति बुधैः विद्वद्भिः अपि उच्यते. अतः सामान्यरूपेण केवलं ज्ञानं तु भक्तिर्न भवति. प्रेमपूर्वकसन्ततस्मृतिः एव भक्तिः. अतः अतस्तमेव विद्वानमृत इह भवति, नान्यः पन्था विद्यते जनाय. तमेव विदित्वा अमृत इह भवति, तं परमात्मानं विदित्वा उपास्य प्रेमपूर्व अनुध्यानं कृत्वा एव कृत्वा अत्रैव अमृतो भवति. अत्र ब्रह्म समश्नुते, अत्रैव परमात्मानम् अवाप्नोति. नाम सततपरमपुरुषदर्शनेन सः परमपुरुषः वारं वारम् एतस्मै स्वीयं दर्शनसुखं प्रयच्छति इत्यर्थः. इहैव अन्यः मार्गः नास्ति परमपुरुषस्य प्राप्तौ. एतद्विना, भक्तिं विना अन्यः कोऽपि मार्गः स्यादिति कृत्वा कदाचित् इतस्ततः अटनं कुर्युः, परन्तु तादृशः कोऽपि मार्गः नास्ति. सर्वोऽपि मार्गः एकत्र पिहितः एव. कदाचित् वयं जानीमः, वारं वारं यज्ञयागाद्यनुष्ठानादिकं करोमि, तीर्थयात्रादिकं करोमि, इतस्ततः भगवद्भागवतसेवादिकं करोमि, सततम् एतत् सर्वमपि शृणोमि, एवञ्च स्वीयं कर्तव्यं यद्वर्तते धनार्जनाद्यर्थं विद्यते, अन्येभ्यः किमपि साख्यं कर्तव्यम् इत्येवं रूपेण उद्योगादिकं प्रदीयते इत्येवं रूपेण तादृशकार्यादिकं करोमि, समाजसेवादिकमेव, तेनैव मोक्षो भवति इत्येवं रूपेण न चिन्तनीयं. तत्सर्वं सहयोगिकारणं, तेन मोक्षः न भवति. मोक्षः सततपरमपुरुष अनुध्यानेनैव भवति. करोतु कामं समाजसेवादिकं, करोतु कामं यज्ञयागादिकं, करोतु कामं कथाप्रवचनादिकं, परन्तु तत्र सर्वत्रापि कथाप्रवचनादिषु समाजसेवादिषु न केवलं तावदेव क्रियमाणयज्ञयागाद्यनुष्ठानादिषु अपि सततपरमपुरुष अनुध्यानं वर्तते चेदेव मोक्षः, अन्यथा तु न. अतः प्रेमपूर्वकमनुध्यानं विना अन्यः मार्गः नास्ति. नान्यः पन्था विद्यते अयनाय, अयनाय प्राप्त्यै मोक्षाय. अन्यः पन्थाः, पन्थाशब्दः मार्गपर्यायः, नित्यबहुवचनान्तः पन्थाः इत्येवं रूपेण. अन्यः मार्गः नास्त्येव. इतोपि स्पष्टरूपेण गीतायामेव सः एव कृष्णः युद्धक्षेत्रे अर्जुनम् उद्दिश्य पुनः उपदिशत्यपि किमिति, अन्यः मार्गः नास्ति इति. नान्यैर्वेदैर्न तप नाहं वेदैर्न तपसा न दानेन न चेज्यया. शक्य एव भक्त्या शक्य एवं विधो द्रष्टुं
दृष्टवानसि मां यथा विश्वरूपदर्शनरूपेण सः परमात्मा अर्जुनाय स्वीयं दर्शनम् अकार्षीत्। किमिति? पूर्णरूपेण परिपूर्णस्य विश्वस्यैव प्रपञ्चस्यैव दर्शनं स्वशरीरे एव सः तस्मै अकारयत्। तदानीं वदति, हे अर्जुन, यदिदानीं त्वं माम् अपश्यत् खलु विश्वरूपेण विद्यमानं मां, तदपि कथं? भवता तु द्रष्टुं शक्यं नासीत्। मया एव चक्षुः दिव्यं ददामि ते चक्षुः इत्येवं रूपेण चक्षुः दत्तं। दत्तेन चक्षुषा भवता त्वया मदीयं दर्शनं कृतं खलु। एतादृशं दर्शनं न हि सर्वेषां कृते प्राप्यं वर्तते। यत् त्वम् इदानीं दृष्टवानसि तत् अन्यैः कैश्चिद्भिरपि द्रष्टुं शक्यं नास्ति। एवं विधः शक्यः द्रष्टुं न शक्यः। कैः? बहवः योगिनः वर्तन्ते खलु, बहवः उपासकाः सन्ति खलु, बहवः आराधकाः वर्तन्ते खलु, बहवः यज्ञयागाद्यनुष्ठातारः वर्तन्ते खलु, तैः सर्वैरपि भवान् दृष्टः एव खलु। असङ्ख्याः साधवः वर्तन्ते, तैरपि दृष्टं स्यात् चेत् न। भक्ति चतुःशास्त्रपाण्डित्यं भवेत्, वेदचतुष्टयमपि तेन अधिगतं स्यात्, तथापि अयम् एवं रूपेण द्रष्टुं योग्यः न। न वेदैः न तपसा अहर्निशं तपः आचरितं तेनापि अहं प्राप्यः द्रष्टुं योग्यः नास्मि। न तपसा न दाने च न दानेन सर्वस्वदक्षिणाकं यागं कृतं तेन अहं द्रष्टुं शक्यः इत्येवं रूपेणापि मा भावय। स्पष्टयति, न दानेन न इज्यया, इज्या यज्ञः सत्रादिकं दीर्घयागादिकं द्वादशदिनावधि त्रिंशद्दिनावधि द्वात्रिंशद्दिनावधि वर्षपूर्णं पूर्णं इत्येवं रूपेण यागादिकं महायागादिकं यच्चलति तादृशयागादिनापि अहं न हि द्रष्टुं योग्यः। यदिदानीं त्वं माम् अपश्यत् तत्र केवला भक्तिः अपेक्षिता, शरणागतिः अपेक्षिता। मयि परिपूर्णरूपेण यदि त्वं समर्पितः तर्हि अहं त्वत्कृते त्वत्प्रीत्या प्रीतः स्वयमेव प्रकाशयामि। अतः भक्ति, भक्त्या त्वनन्यया शक्यः, अनन्या भक्तिः, थोड़ा यहाँ थोड़ा वहाँ न चलत, इतः अत्र किंचित् तत्र किंचित् न चलत, अनन्या भक्तिः स्यात्। भवन्तं विना अन्यः नास्त्येव, भवतः एकस्यैव सततम् अनुध्यान, अन्यत्र सर्वत्रापि तवैव अनुध्यान। मदीय नित्यनैमित्तिकादि कर्मस्वपि सर्वत्रापि सामग्र्यादिष्वपि प्रत्येकस्मिन् मन्त्रेपि प्रत्येकस्मिन् वस्तुजातेपि प्रत्येकेष्वपि एतेषु सर्वेष्वपि याजकेष्वपि सर्वत्रापि अणुरेणुतृणकाष्ठादिषु यदा च तवैव अनुध्यानं करोमि। यद् यदा च ममैव अनुध्यानं त्वं करोषि तदानीमेव अहं त्वया प्राप्यः। अथ व्यक्ति अनन्या भक्तिः तैलधारावत् अविच्छिन्न परमप्रेमपूर्विक सन्ततस्मृतिः। सततस्मरणं वर्तते, परमात्मनि प्रेमविशेषः नास्ति, प्रीतिविशेषः नास्ति, तर्हि सः प्राप्यः न भवति। परमात्मनि परमपुरुषे अत्यन्ता प्रीतिः स्यात्, परमप्रेमस्य तदानीमेव प्राप्यः। यथा वरराजस्य कन्यायां प्रीतिः वर्तते, तदपेक्षया दशगुणितक्रमेण प्रीतिः स्यात्, तदानीमेव अयं प्राप्यः। अथावति स्पष्टयति,
ಇದೆ. ಅನನ್ಯಯ ಭಕ್ತ್ಯಾ ಏವ ಅಹಂ ಶಕ್ಯ ಅಹಮೇವಂ ವಿಧೋರ್ಜುನ ಕಿಂ ಶಕ್ಯ ಜ್ಞಾತುಂ ಶಕ್ಯ ದ್ರಷ್ಟುಂ ಶಕ್ಯ ಪ್ರವೇಷ್ಟುಂಚ ಶಕ್ಯ ಜ್ಞಾತುಂ ದ್ರಷ್ಟುಂಚ ತತ್ವೇನ ಪ್ರವೇಷ್ಟುಂಚ ಪರಂತಪ. ಹೇ ಪರಂತಪ ಅರ್ಜುನ, ಯದಿ ಅನನ್ಯಾ ಭಕ್ತಿರಸ್ತಿ ತದಾನೀಂ ತ್ವಂ ಮಾಂ ದ್ರಷ್ಟುಂ ಶಕ್ನೋಷಿ ತದಾನೀಂ ಮಾಂ ವೇತ್ತುಂ ಶಕ್ನೋತಿ ಜ್ಞಾತುಂ ಶಕ್ನೋಷಿ ತದಾನೀಮೇವ ತ್ವಂ ಮಾಂ ಪ್ರವೇಷ್ಟುಮಪಿ ಶಕ್ನೋಷಿ ನಾಮ ಮೋಕ್ಷಮಪಿ ಅಧಿಗಂತುಂ ಶಕ್ನೋಷಿ ಇತಿ ಸ್ಪಷ್ಟಯತಿ. ಇತ್ಯನಯೋ ಏಕಾರ್ಥತ್ವಂ ಸಿದ್ಧಂ. ಏತಾದೃಶ ವಾಕ್ಯಾನಾಂ ಆಲೋಕನೇನ ಏತತ್ ಸ್ಪಷ್ಟಂ ಭವತಿ ಪರಮಪ್ರೀತಿ ರೂಪ ಸಂತತ ಸ್ಮೃತಿಹಿ ಏವ ಅನುಧ್ಯಾನಂ ಉಪಾಸನಂ ತಾದೃಶೇನೈವ ಉಪಾಸನೇನ ಸಹ ಪ್ರಾಪ್ಯಃ. ಅತಃ ಉಪಾಸನವಿದೆ ಚೇತ್ ಕೇವಲಂ ಪರಮಪುರುಷ ವಿಷಯಕಂ ಸಾಮಾನ್ಯಂ ಜ್ಞಾನನ್ನ ಐತೆ ಕೇವಲಂ ಪಾಷಾಣಕಲ್ಪಂ ಜ್ಞಾನಂ ವರ್ತತೆ ಚೇತ್ ತೇನ ಈಶ್ವರ ಜ್ಞಾನೇನ ಮೋಕ್ಷಃ ನ ಭವತಿ. ಐತೆ ಈಶ್ವರ ಜ್ಞಾನಂ ಘಟಪಟಾದಿ ಜ್ಞಾನ ಸದೃಶನ್ನ ಪರಮ ಪ್ರೀತಿಪೂರ್ವಕಂ ಜ್ಞಾನ ಸತತ ಅನುಧ್ಯಾನ ಉಪಾಸನ ತಾದೃಶ ಉಪಾಸನೇನ ಪ್ರಾಪ್ಯ. ಅತಃ ಉಪಾಸನಂ ನಾಮ ಕಿಮಿತಿ ಚೇತ್ ಇದಂ ಉಪ ಸಮೀಪೆ ಕೇವಲಂ ಆಸನಂ ವಿಸ್ತಾರ್ಯ ಗಾದೀಪತಿ ರೂಪೇಣ ಉಪವಿಶತಿ ಚೇತ್ ಸಹ ಪ್ರಾಪ್ಯೋ ನ ಭವತಿ. ಗಾದೀಪತಿ ರೂಪೇಣ ಉಪವಿಶ್ಯ ತತ್ರ ಪರಮಪುರುಷಸ್ಯ ಸತತಮನುಧ್ಯಾನ ಕರ್ತವ್ಯ ಪರಮಪ್ರೀತ್ಯ ಕರ್ತವ್ಯ ಪಾಷಾಣ ಸದೃಶಂ ಜ್ಞಾನನ್ನ ಭವಿತವ್ಯ ಪರಮಪ್ರೀತಿಪೂರ್ವಕ ಸತತ ಅನುಸ್ಮರಣೇನ ಸಹ ಪ್ರಾಪ್ಯ. ತಾದೃಶ ಸತತ ಅನುಸ್ಮರಣಮೇವ ಪರಮಪ್ರೀತಿಪೂರ್ವಕಂ ಯದ್ವರ್ತತೆ ತದೇವ ಉಪಾಸನಂ. ತತ್ರ ಇತಿ ಉಪಾಸನ ತದೇವ ಉಪಾಸನಮಿತಿ ಇದಂ ಉಪಾಸನ ಸ್ವರೂಪಂ ಏವಂಚ ಪರಬ್ರಹ್ಮ ಸ್ವರೂಪಂ ಅಸ್ಮಿನ್ ಷಟ್ಕೆ ದ್ವಿತೀಯ ಷಟ್ಕೆ ಪ್ರತಿಪಾದ್ಯತೆ. ಪರಂತು ಇದಾನೀಂ ಸಪ್ತಮೇ ಅಧ್ಯಾಯೇ ಕೋ ವಿಷಯಃ ತ್ರಿಂಶತ್ ಶ್ಲೋಕಾತ್ಮಕಃ ಯೋಯಂ ಸಪ್ತಮಃ ಅಧ್ಯಾಯಃ ವರ್ತತೆ ತಸ್ಯ ವಿಷಯಃ ಕಃ ಇತಿ ಚೇತ್ ತದಪಿ ಸ್ಪಷ್ಟಯತಿ. ತತ್ರ ಸಪ್ತಮೇ ತಾವತ್ ಯದೆ ಉಪಾಸ್ಯಭೂತ ಪರಮಪುರುಷ ಸ್ವರೂಪಯಾಧಾತ್ಮ್ಯಂ ಪ್ರಕೃತ್ಯಾ ತತ್ತಿರೋಧಾನಂ ತನ್ನಿವೃತ್ತಯೇ ಭಗವತ್ ಪ್ರಪತ್ತಿಃ ಉಪಾಸಕ ವಿಧಾ ಭೇದೋ ಜ್ಞಾನಿನಃ ಶ್ರೈಷ್ಠ್ಯಂಚ ಉಚ್ಯತೆ. ಸಪ್ತಮೇ ಅಸ್ಮಿನ್ ತ್ರಿಂಶತ್ ಶ್ಲೋಕಾತ್ಮಕೆ ಅಧ್ಯಾಯೇ ಕಿಮುಚ್ಯತೆ ಇತಿ ಚೇತ್ ಸ್ಪಷ್ಟರೂಪೇಣ ಏಕೈಕಶಃ ಉಕ್ತಂ ವಿರ್ಜೇತ್ ಪರಮಪುರುಷ ಸ್ವರೂಪ ಯಾಥಾತ್ಮ್ಯಂ ಪರಬ್ರಹ್ಮ ವಿಷಯಕ ಯಥಾರ್ಥ ಜ್ಞಾನಂ ಸಹ ವಿಷಯ ಅಸ್ಯ ಅಧ್ಯಾಯಸ್ಯ ನಾಮ ಪರಮಾತ್ಮಸ್ವರೂಪಂ ವಿಷಯ. ಪರಮಾತ್ಮಸ್ವರೂಪಂ ವಿಷಯ ತದತ್ರ ಪ್ರತಿಪಾದ್ಯತೆ. ಪರಂತು ಪ್ರತಿಪಾದಿತಂ ಏವಮೇವ ಅವಗಂತುಂ ನ ಶಕ್ಯತೆ. ಪ್ರಕೃತಿ ತಿರೋಹಿತಾ ಭವತಿ ಚೇತ್ ಪರಮಾತ್ಮನಂ ನಾವಗಂತುಂ ಶಕ್ನೋತಿ ನ ಅವಗಂತುಂ ಶಕ್ನುಯಾತ್. ಅಥ ವದತಿ ಪ್ರಕೃತ್ಯಾ ತಜ್ಞಾನಂ ತಿರೋಹಿತಂ. ಕಿಂ ಜ್ಞಾನಂ ಪರಮಪುರುಷ ಜ್ಞಾನ. ವಯಂ ಅಸಕೃತ್ ಪರಮಾತ್ಮ ಸ್ವರೂಪ ವಿಷಯಕಂ ಪ್ರವಚನಾದಿಕಂ ಕುರುಮಃ ಚೇದಪಿ ಪುರತಃ ಏವ ಉಪವಿಷ್ಟಃ ತಥಾಪಿ ನ ಜ್ಞಾತುಂ ಪ್ರಭವತ್. ಕಿಮರ್ಥಂ ತತ್ಕೃತೆ ಪ್ರಕೃತ್ಯಾಃ ತಿರೋಧಾನಂ ವರ್ತತೆ. ನಾಮ ವರ್ಗೇ ಅಪಿ ಉಪವಿಶ್ಯ ಆಚಾರ್ಯಮೇವ ಸತತಂ ಪಶ್ಯನ್ನಪಿ ತದೀಯಂ ಚಿಂತನವನ್ಯತ್ರೈವ ಭವತಿ. ನಾಮ ಪ್ರಕೃತಿ ಆಕರ್ಷತಿ ಏನು ಅತಃ ಪ್ರಕೃತ್ಯಾ ತಿರೋಹಿತಃ. ಅತಃ ಉಕ್ತಂ ಶ್ರೋತುಂ ನ ಭವತಿ ನ ಪ್ರಭವತಿ. ಶ್ರವಣಮೇವ ನಾಭೂಚ್ಯ ಧಾರಣಂ ಕುತ್ರ ಧ್ಯಾನಂ ಕಥಂ.
अतः तदपि स्पष्टयति परमात्मस्वरूपम् अवगन्तव्यं तस्य अनुस्मरणं कर्तव्यं तदेव उपासनं परन्तु उपासनं तावत् सुलभरूपेण न भवति यतोहि परमात्मस्वरूप अवगमनवेलायामेव अस्मत्कृते प्रकृतितिरोधानमायाति प्रकृतिः एनम् आकर्षति किमर्थम् इदानीमेव परमात्मज्ञानं वृद्धा वयः यदा भवति तदानीं पश्यतु अशीत्यनन्तरं वा षष्टि अनन्तरं वा भवेत् इदानीं मास्तु आगच्छ संसारे विवाहादिकं करोतु पुत्रपौत्रादिकम् उत्पादयतु अत्र भवे विद्यमानं यत् कार्पण्यादिकं वर्तते तत्र पूर्णरूपेण समाक्रान्तो भवतु धनार्जनादिकं करोतु भव्यभवनादिकं निर्मातु एवञ्च अन्येषां तत्रापि एवं रूपेण अधिकं धनादिकम् आर्ज्यते चेत् तेन बहूनां कृते साह्यं कर्तुं शक्यते अतः त्वं लक्षाधिपो भव कोट्यधिपो अधिपो भव बिलियनैर्भव इत्येवं रूपेण सर्वत्रापि आकर्ष्य एनं परिपूर्णरूपेण निराकारयति अतः प्रकृतिः तस्य तिरोधानं तदपि स्पष्टयति परमात्मस्वरूपम् उपपादयति प्रकृत्या एव परमपुरुषज्ञानस्य तिरोधानं भवति तर्हि तिरोहितस्य तिरोधानस्य निर्वापणं कथं दूरीकरणं कथं प्रकृतिः माम् आकर्षणं न कुर्यात् तदर्थं किं कर्तव्यं तन्निवृत्तये भगवत्प्रपत्तिः यदा च भगवति शरणागतो भवति तदानीं तस्य निवृत्तिः भवति नाम प्रकृत्या आकर्षणं भवति चेदपि परमात्मनि यदा शरणागतः तदानीं तत्र आकृष्टो न भवति नाम परमपुरुषस्य अनुध्यानं कुर्वन्नेव प्रकृतावपि भवति चेत् संसारेपि भवति चेत् नाम संसारः विरोधः नास्ति विरुद्धः नास्ति संसारे भगवच्चिन्तनं विना वयं भवामः खलु सः विरोधः नाम भवेत् प्रकृतिः आकर्षत्येव एषः गच्छेदपि संसारमपि निर्वर्तनमपि कुर्यात् स्वकीयप्रारब्धकर्मानुगुणं दारापुत्रपौत्रादिकमपि प्राप्नुयात् धनार्जनमादिकमपि कुर्यात् परन्तु सर्वत्रापि धर्मः सदाचारः सततं परमपुरुषस्य अनुसन्धानं परमपुरुषे शरणागतो भूत्वा संसारे प्रविशे यथा मठाधिपतयः साधवः परमहंसाः सन्यासिनः धृतकाषायधारिणः तथापि ते परमपुरुषे शरणागताः भूत्वा एव संसारस्य भवस्य भवे विद्यमानानां हरिभक्तानाम् अन्येषाञ्च सेवादिद्वारा परमपुरुष आराधनमेव कुर्वन्ति नाम परमपुरुषे शरणागतो भूत्वा तत्करोति चेत् क्लेशो नास्ति गृहस्थो भव परन्तु शरणागतो भूत्वा परमपुरुषे शरणागतो भूत्वा परमपुरुषसेवायै गृहस्थो भव तदानीं विरोधो नास्ति परमपुरुषसेवायै उद्योगं कुरुष्व वाणिज्यक्षेत्रं प्रविश तदानीं विरोधो नास्ति अतः भगवच्छरणागतिः अपेक्षिता तदानीं प्रकृतेः तिरोधानं निवृत्तं भवति प्रकृत्या येन एषः आकृष्टः न भवति एकवारं द्विवारं वा भवेत् परन्तु झटिति जागृतो भवति कथं जागृतो भवति इति चेत् भगवत्प्रपत्तिः अस्ति अतः भगवति शरणागतः भगवत्स्मरणं भवति झटिति परित्यजति आयाति परमपुरुषस्य आराधनं करोतु अहर्निशम् अतः भगवत्प्रपत्तिः प्रकृतेः तिरोधायकं भवति प्रकृतितिरोधानं भवति चेत् तिरोहितस्य प्रकृतेः अपाकरणं दूरीकरणं भवति चेत् तदानीं भगवत्साक्षात्कारः शक्यः तर्हि तिरोधानं कर्तव्यं तदर्थं भगवत्प्रपत्तिः भवेत् भगवत्प्रपत्तिः कदा भवति इति चेत् उपासनेन भवति
कासा उपा उपासना तैलधारावत् अविच्छिन्न स्मृतिसन्ततिः परमप्रेम्णा प्रीतिर्नास्ति केवलम् अनुस्यूतस्मृतिसन्ततिः अस्ति चेत् तदानीं न भवति. परमप्रेम्णा परमपुरुषस्य अनुध्यानं तदेव उपासनं. तत्र उपासनेऽपि भेदः अस्ति, तादृश उपासकभेदविधाभेदः अपि. उपासकानां मध्ये आर्तः, जिज्ञासुः, अर्थार्थी, ज्ञानी इत्येवं रूपेण योऽयं भेदः वर्तते. गृहस्थोऽपि उपासकः, सन्न्यासी अपि उपासकः, तपस्वी योऽयम् अरण्ये उषित्वा करोति सोऽपि उपासकः. यश्च वणिक् स्वयं वाणिज्यकार्यादिकं कुर्वन् परमपुरुषे शरणागतो भूत्वा निरन्तरमनुध्यानं करोति सोऽपि उपासकः. अतः तेषां मध्ये भेदः अस्ति, परन्तु ते सर्वेपि उपासकाः एव. अतः स्वे स्वे कर्मणि अभिरताः अपि परमपुरुषे शरणागताः परमपुरुषम् अवाप्तुं शक्नुवन्ति, मुक्ताः भवितुमर्हन्ति. अन्यः मार्गः नास्ति, तदपि ज्ञातव्यम्. यदि कदाचित् अन्यः मार्गः भवेत् तर्हि तत् अन्विष्य एतत् मास्तु, भक्तिः क्लिष्टकरा, तत् कर्तुं न शक्यते, अन्यं कमपि मार्गं वयम् अन्विषामः इति वक्तुं शक्यते. इतः मेल्कोट् गन्तव्यं, तर्हि बस् नास्ति चेत् ट्रैन्, ट्रैन् नास्ति चेत् एवं रूपेण फ्लैट् स्वीकुर्मः, तदपि नास्ति चेत् इदानीं तदपि नास्ति, अतः नटराजा सर्वेस् इति चेत् चलनं तेन प्राप्तुं शक्नुमः. अत्र मार्गान्तरमस्ति, परन्तु परमपुरुषप्राप्तौ मोक्षे अन्यः मार्गः नास्ति. विद्यमानः मार्गः एक एव, सः मार्गः भक्तिः एव. भक्त्यर्थं भक्तिः शरणागतिः एव. शरणागतः एव परमप्रेम्णा तस्य परमपुरुषस्य निरन्तर अनुध्यानं कर्तुं शक्नोति. तादृश अनुध्यानं तदेव भक्तिः उपासनं. तादृश उपासनेनैव सः प्राप्यः. एतादृश उपासने उपासनं कुर्वाणाः ये परम् उपासकाः वर्तन्ते तेषु भेदः अपि सम्भवत् इति तत्सर्वमपि अत्र विषयरूपेण उपादाय अस्मिन् अध्याये उपदिश्यते. एवञ्च परमपुरुषस्वरूपं प्रकृत्या तस्य तिरोधानं भगवत्प्रपत्तिः एवञ्च उपासकविधाभेदः इति चत्वारः मुख्याः अस्य विषयः, अस्य अध्यायस्य विषयः. एवञ्च पञ्चमः उपासकप्रकारो यो वर्तते तत्र ज्ञानीभक्तः श्रेष्ठः इति. तादृशज्ञानीभक्तः आर्तः, जिज्ञासुः, अर्थार्थी, दुःखमस्ति तन्निवृत्त्यर्थं भगवत्प्रपन्नो भवति, भगवति ध्यानं भगवद्ध्यानं करोति. जिज्ञासा वर्तते अतः भगवत्